अक्षस्त्रक् परशुं गदेषु कुलिशं पद्मं धनुष्कुंडिकां दंडं शक्तिमसिं च चर्म जलजं घंटासुराभाजनं शूलं पाशसुदर्शने च दधतिं हस्ते प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महा लक्ष्मीं सरोजस्थितां। अथ द्वितीयोऽध्यायः। ॐ ह्रीं ऋषिरुवाच। देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यै देवसैन्यं पराजितम् जित्वा च सकलान् देवा निद्रोर्भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तद्वन् महिषासुरचेष्टितम् त्रिदशः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्नलिनेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् सह स्वयमेवाधितिष्ठति स्वर्गान्निराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वः कथितं सर्व मम रारिविचेष्टितम् शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजः तच्चैक्यं समगच्छत। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतम् दद्रशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभुन्नारी व्याप्तलोकत्रयं त्विषा यदभुच्छां भवं तेजस् तेनाजायत तन्मुखम् याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जंघोरु नितम्बस्तेजसा भुवः। ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूता
प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावक तेजसा भ्रुवौ च संध्ययोस्तेज श्रवणावनिलस्य च अन्येषां चैव देवानां संभवस्तेजसां शिवा ततः समस्त देवानां तेजो राशि समुद्भवाम् ताम विलोक्य मुदं प्रापु रमरा महिषार्दितः ततो देवा ददुस्तस्यै स्वानि स्वान्यायुधानि च शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकदृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शंखं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेशुधि वज्रमिन्द्रः समुत्पाट्य पुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमो दण्डम् पाशं चाम्बूर्पतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्ता स्वंगुलेषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्यूरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिमवान्वाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितम् नागहारं ददौ तस्यै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादौ चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभः अमायताती महता प्रतिशब्दो महानभूत् चक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधराः जयति देवाश्च मुदा तामूचुः सिंहवाहिनी तुष्टुवुर्मूनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आकिमेतदिति क्रोधा दाभाष्य महिषासुरः अभ्यधावततं शब्दम् अशेषैरसुरैर्वृतः स
सददर्श ततो देवीं व्याप्तलोकत्रयां त्विषा पादाक्रांत्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्जानिस्वनेनतां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृत्ते युद्धं तया देव्यासुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तै रादीपितदिगंतरं महिषासुरसेनानी चिक्षुराक्षो महासुरः युधे चामरश्चान्यै चतुरंगबलान्वितः रथानामयुतै षड्भिः रुदग्राख्यो महाहनुः पञ्चाशद्भिश्च नियुतै रसीलो मा महासुरः अयुतानां शतै षड्भिर् बाष्कलो युयुधे रणे गजवाजि सहस्रोघै रनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् न युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युयुधुः संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनाग्रहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभुन्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिञ्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवी खड्गप्रहारैस्तु ते त्वं हन्तु प्रचक्रमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लिलयैव प्रविच्छेद निजशस्त्राष्ट्रवर्षिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमाना रणेऽम्बिका त एव सद्य सम्भूता गणाशतसहस्रशः युयुधुस्ते परशुभिर्भिन्निपालासि पट्टिशैः नाशयन्तौ सुरगणान् देवी शक्त्युपबृंहिता अवादयन्तपटहान् गणः शङ्खास्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुराम्बुविपाशेन बद्ध्वा चान्यानकर्षयत्
केचिद्विधा कृतास्तिक्ष्णैः खड्गपास्तैस्तथा परे विपोथिता निपातेन गदया भुविशेरते वेमुश्च केचि द्रुधिरं मुसलेन भृशं हता केचिन्निपतिता भूमौ भिन्नः शूलेन वक्षसि निरन्तराशरौधेन कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमोचुस्त्रदशार्दनः केषांचित् बाहवश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विदारितः विच्छिन्नजङ्घास्त्वपरे पेतुरुव्या महासुरः एकबाहवक्षिचरणः केचिदेव्या द्विधा कृता छिन्नेऽपि चान्यशिरसि पतितः पुनरुत्थितः ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रितः कबन्धाश्चिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवि मन्ये महासुरा पातितैरथनागाश्चै रसुरैश्च वसुन्धरा अगम्याः सा भवः तत्र यत्राभूत्स महारणः शौणितौ धामहानद्यः सद्यस्तत्र प्रसुत्स्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम् क्षणेन तन्महासैन्यम् असूराणाम् तथाम्बिका निन्ये क्षयम् यथा वह्नि स्तृणदारुमहाचयम् स च सिंहो महानाद मुत्सृजन्धुतकेसरः शरीरे व्योमरारीण मसूनीव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरै यथैषां तुतुषुर्देव पुष्पवृष्टिमुचो दिवि श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सत्या सन्तु श्रीजगदम्बार्पणमस्तु।